त्रयोविंशतिदशकं दशकं 23 दक्षचरितं चित्रकेतु उपाख्यानञ्च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं व्यधित सर्गविवृद्धिकामः आविर्बभूविथ तदालसदष्टबाहुः तस्मै वरं दधितताञ्च वधूमसिग्नीम् तस्यात्मजास्तु अयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्रवासमृषये स मुमोच शापं भक्तोत्तमस्तु ऋषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् अजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेनविषये किल चित्रकेतुः पुत्राग्रही नृपतिः अङ्गरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नीसङ्घैः अमुह्यत्तवचस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिराविमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिं न्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वापि अकुण्ठमतिः अन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतः नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वम् अनुगृह्य तिरोदधात त्वद्भक्तमौलिरथ सोऽपि च लक्षलक्षं वर्षाणि हर्षुलमनाः भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितः ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरौप्यगिरिमाप्य महत्समाजे निःशङ्कम् अङ्ककृतवल्लभम् अङ्गजारिं तं शङ्करं परिहसन् उमयाभिषेपे निःसम्भ्रमस्त्वयम् अयाचितशापमोक्षः वृत्रासुरत्वम् उपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिः इन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदः मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश। ओम श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द।
नारायण अखिलगुरो भगवन्नमस्ते।